प्रागेवाचार्यपुत्रा हृतिनिशमनया स्वीयषट्सूनुवीक्षां काङ्क्षन्त्या माधुरुक्त्या सुतलभुवि बलिं प्राप्य तेनाचितस्त्वं धातुशावादिरन्यान्वितकशिपु भवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयताः पूर्वपुत्रान् मरीचेः। श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामो मिथिलां प्रापिततापसैः समेतः गच्छन् द्विमूर्तिरुभयोः युगपन्निकेतम् एकेन भूरिविभवैः वीतोपचारः अन्येन दद्दिनभृतैश्च फलौदनात्यैः तुल्यं प्रसेदित ददात च मुक्तिमाभ्यां भूयो दद्वारवद्या द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्ध्यात् इति किल कथयन् विश्ववोढाप्यसोढाः जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्डिताञ्चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपद प्रेक्षणेनेति मन्ये नष्टा अष्टास्य पुत्राः पुनरपि तव तूपेक्षया कष्टवादः स्पष्टो जातो जनानाम् अददवसरे द्वारकामारपात्तः मैत्रात् तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोदं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतसुतः सन्निवेक्ष्ये कृशानुं मानीसत्त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्धानसूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे याम्यामैन्द्रीं तदान्याः सुरवरनगरीत् विद्यया साध्यसद्यो मोघोद्योगपतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत् सार्धं तेन प्रतीचीं दिशमदिजविना स्यन्दनेनाभियातो लोकालोकं व्यतीतः तिमिरभरमतो चक्रधाम्ना निरुन्धन् चक्रां सुक्लिष्टदृष्टिं तितमतविजयं पश्य पश्येति वारां पारे त्वं प्रातदर्शः किमपि हि तमसां दूरदूरं पदं ते तत्रासीनं भुजङ्गादिपशयनतले दिव्यभूषायुधात्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनामीशितारं परमिहति शृणामेकमत्तं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमितक्षेमरूपं युवां मामेव द्वावधिगविवृदान्तर्हिततया विभिन्नौ सन्द्रष्टुं स्वयमहममहार्षं द्विजसुतान् नयेतं द्राकेतान् इति खलु विदीर्णान् पुनरमून् द्विजायादायादाः प्रणुतमहिमा पाण्डुजनुषा एवं नानाविहारैः जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् ईजानो यज्ञभेदैः अतुलविहृदिभिः प्रीणयन् येन नेत्राः भूभारक्षेपदम्बात् पदकमलजुषां मोक्षणायावतीर्णः
पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजतारूषितस्त्वं व्यलासीः प्रायेण द्वारवद्या अवृददयितदा नारदस्त्वद्रसाद्रः तस्माल्लेभे कदाचित् खलु सुकृतनिधिः त्वत्पिता तत्त्वबोधं भक्तानामग्रयायी स च खलु मतिमान् उद्धवस्त्वत्त एव प्राप्तो विज्ञानसारं स किल जनहितायाधुनास्ते बदर्यां सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिरतुलैः आश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमहुः सर्वदा सर्वलोकाः सत्वं विश्वार्तिशान्ते पवनपुरपते भक्तिपूर्ते च भूयाः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।